పూజిస్తాము. అందరూ స్వాహాకారం చెప్పండి. ఓం అధిద్రవాశ్వానౌ ధారమేయౌ చతురక్షౌ శబలౌ సాధునావధ అధా పితॄన్ సువిదత్ర అపీహి యనేన ఏ సధమాదం మదంతి. ఓం యౌ దేశ్వానౌ యమరక్షితారౌ చతురక్షౌ పదిశతి మృచక్షసా ताभ्यां राजन् परिदुह्येनं स्वस्त्यस्मानमीवं वद्देहि. ॐ वरुणसावसुतृभावुदं बलौ यमस्य दूतौ चरतो जना अनु तावस्मभ्यं दृशये सूर्याय पुनर्दातामसुमध्येह भद्रम्. ॐ सोम एकेभ्यः भवते घृतमेक उपासते येभ्यो मधुप्रधावती ताश्चिदेवाभिगच्छतात्. ॐ ये चित्पूर्वऋतसाता ऋतजाता ऋतावृतः ऋषिन्तपस्वतो यमतपोजाभिगच्छतात्. ॐ तपसा ये अनादृश्या तपसा ये स्वर्ययुः तपो ये चक्रिरे महस्ताश्चिदेवाभिगच्छतात्. ॐ ये युध्यन्ते प्रधनेषु शूरासो ये धनुर्यजः ये वासहस्रदक्षिणास्ताश्चिदेवाभिगच्छतात्. ॐ सहस्रणीधाः कवयो ये गोपायन्ति सूर्यं ऋषितपस्वतो यमतपोजा अभिगच्छतात्. ॐ शोणास्मै भव पृथिव्यन्तरिक्षरा निवेशनि यच्छास्मै शर्म सप्रदाः. ॐ असम्बाधे पृथिव्या उरौ लोके निधीयस्व स्वधायाश्च कृषे जीवन्तास्ते सन्तु मधुश्च्युतः. ॐ हयामि ते मनसा मनयेमान् गृहा उपजुजुषाणयेहि सङ्गच्छस्व पितृभिः संयमेन स्योना स्वानाथा उपवान्तु शग्माः. ॐ उत्वा वहन्तु मरुत उदवाः उदपृतः अदेन कृण्वन्तः शीतं वर्षेणोक्षन्तु बालिते. ॐ उदह्वमायुरायुषे क्रत्वे रक्षाय दिवसे स्वां गच्छतु ते मनो अधा पितॄरुपद्रव. ॐ माते मनो मासोर्माङ्गानामारसस्य ते माते हस्ततन्वः किञ्चनेह. ॐ मात्वा वृक्षसम्बाधिष्टमादेवी वृथिरीमहि लोकं पितृषु वित्वैधस्व यमराजसु. ॐ यत्ते अङ्गमतिहितं पराचैरपाना प्राणो यमुवाते परेतः तत्ते सङ्गत्य पितरः सनीडाघासाघासं पुनरावेशयन्तु. ॐ अपेमं जीवारुधन् गृहेभ्यस्तं निर्वहता परिग्रामादितः मृत्युर्यमस्यासीत् दूता प्रचेता असून् पितृभ्यो गमयाञ्चकार. ॐ ये तस्य वा पितृषु प्रविष्टा ज्ञातिमुखा आहुतारश्चरन्ति परापुरो निपुरो ये भरन्त्यग्निष्टानस्मात् प्रथमाति यज्ञात्. ॐ संविशन्त्विह पितरः स्वानः सोनं कृण्वन्तः प्रतिरन्तायुः तेभ्यः शकेम हविषा नक्षमाणा यो जीवन्तः शरदा पुरुषीः. ॐ यां ते धेनुं निप्रणामि अमुते क्षीरबोधनं तेनाजनस्याधो भक्तायोत्रा सदजी
मनः ॐ अश्वावतीं प्रतरयातु शेवाराकं वा प्रतरं नवीयः यस्त्वायघानवध्यासो अस्तु मासो अन्यद्विदत भागधेयम् ॐ यमः परो वरो विवस्वान् ततः परं नातिपश्यामि किञ्चन यमे अध्वरो अधिमे निविष्टो भुवो विवस्वानन्वादताना ॐ अपागूहन्नमृतामत्तेभ्यः कृत्वा सवर्णामदधुर्विवस्वते उदासीनावभरद्यत्तदासीदजहादुद्वा मिथुनाधरण्योः ॐ ये निखादा ये परोक्ता ये दुग्धा ये चोदिताः सर्वान् स्थानग्नामः पितॄन् हविषे अत्तवे ॐ ये अग्निदग्धा ये अनग्निदग्धा मध्ये दिवा सधयामादयन्ते त्वं तान् वेत्थयदिते जातवेदा सधया यज्ञं सधितं जुषन्ताम् ॐ शन्तपमादि तपो अग्ने मातन्वं तपः वनेषु शुष्मोऽस्तु ते पृथिव्यामस्तु यदर्हः ॐ ददाम्यस्मावसानमेतद्ययेष आगन्मम वेदभूरिः यमश्चित्वा तत्येतदाहाममैषदाय उपतिष्ठतामिह ॐ इमां मात्रामिमीमहे यथा परं नमासादै शते शरत्सु नो पुरा ॐ प्रेमा मात्रामिमीमहे यथा परं नमासादै शते शरत्सु नो पुरा ॐ अपेमा मात्रामिमीमहे यथा परं नमासादै शते शरत्सु नो पुरा ॐ भीमा मात्रामिमीमहे यथा परं नमासादै शते शरत्सु नो पुरा ॐ निरमा मात्रामिमीमहे यथा परं नमासादै शते शरत्सु नो पुरा ॐ उधिया मात्रामिमीमहे यथा परं नमासादै शते शरत्सु नो पुरा ॐ समिमा मात्रामिमीमहे यथा परं नमासादै शते शरत्सु नो पुरा ॐ ममासि मात्रां स्वर्गामायुष्मान् भूयासं यथा परं नमासादै शते शरत्सु नो पुरा ॐ प्राणो अपानो व्यान आयुश्चक्षुर्दृशये सूर्याय अपरिपरेण वधाय मराज्ञः पितॄन् गच्छ ॐ ये अग्रवाशशमानाः परेयुर्हित्वा द्वेषांस्य न पत्यवन्तः ते द्यामुदादित्या विदन्तलोकं नाकस्य पृष्ठे अधिधिध्यानाः ॐ मुदन्वती द्यौरवमापीनुमतीति मध्यमा तृतीयाः प्रद्यौरिति यस्यां पितर आसते ॐ येन पितो पितरो ये पितामहाय आविविशुर्कुर्वन्तरिक्षं य आक्षियन्ति पृथिवीमुदज्जां तेभ्यः पितृभ्यो नमसा विधेम ॐ इदमिद्वा उवा परं दिवि पश्यसि सूर्यं माता पुत्रं यथासि चाभेनं भूमऊर्नुहि ॐ इदमिद्वा ऊर्ना परं जरस्यन्यदितो परं जायापतिमिवा वाससाधेनं भूमऊर्नुहि ॐ अभित्वोर्नो पृथिव्या मातुर्वस्त्रेण भद्रया जीवेषु भद्रं
तन्मयी स्वधा पितृषु सात्वयी ॐ अग्निशोमावधिकृता शोनं देवेभ्यो रत्नं ददधुर्विलोकम् उपप्रेषन्ति पूषणं यो वहात्यञ्जो यानैः वदिभिस्तत्र गच्छतौ ॐ पूषा त्वेतश्चावयतु प्रविद्वानष्टपशुर्भुवनस्य गोपाः न त्वैतेभ्यः परिददत्पितृभ्यो निर्देवेभ्यः सुविदत्रियेभ्यः ॐ आयुर्विश्वायु परिपातु त्वा पूषा त्वा पातु प्रपदे पुरस्तात् यात्र सते सुकृतो यत्र तायेयुस्तत्र त्वा देवा सविता दधातु ॐ इमौ युनद्भिदेवह्नि असुनीताय वोढवे ताभ्यां यमस्य सदनं समितिश्चावगच्छतात् ॐ एतत्त्वा वासा प्रथमं वाग्दन्नसैतदुहायरिहाभिभा पुरा इष्टापूर्तमनुसङ्क्राम विद्वान् यत्र ते दत्तं बहुधा विबन्धुषु ॐ अग्नेर्वर्म परिगोभिर्ययस्वासां प्रिर्भोर्नुष्वमेधसा पीवसादा नेत्वा धृष्णुर्हरसा जर्भृषाणो दधृग्विधक्ष्यं पर्यङ्कयातै ॐ दण्डं हस्तादाददानो गदासोः सा श्रोत्रेण वचसा बलेन अत्रैव त्वमिहाभयं सुवीरा विश्वामृतो अभिमानी जयेम ॐ धनुर्हस्तादाददानो मृतस्य सहस्रष्ट्रेण वचसा बलेन समावृभाय वसुभूरि पुष्टमार्वं त्वमेध्युपाजीवलोकम् ॐ इयं नारीपतिलोकं वृणानानिपद्यता उपत्वामत्यप्रेतं धर्मं पुराणमनुपालयन्ति तस्यै प्रजा द्रविणं चेहदेहि ॐ मुनीश्वरार्यभिजीवलोकं गता सुमेधमुपशेषयेहि हस्तग्राभस्य दधिशो समेदं पत्युज्जनित्वमभिसम्बभूथ ॐ अभस्यं युवतिं नीयमानां जीवामृतेभ्यः परिणीयमानाम् अन्धेन यत्तमसा प्रावृतासि प्राप्तो अपाचीमनयं तदेनाम् ॐ प्रजानत्यग्ने जीवलोकं देवानां बन्धामनुसञ्चरन्ति आचयन्ते गोपतिस्तं जुषस्व स्वर्गं लोकामधिरोहयैनम् ॐ उपद्यामुपवेत समवत्तरो नदीनाम् अग्ने पित्तामपामसि ॐ यत्त्वमग्ने समरहस्तमुनिर्वापया पुनः कियां वत्र रोहतो खाण्डदुर्वाव्यङ्कषा ॐ इदं दयेकं परमोदयेकं तृतीयेन ज्योतिषा संविशस्व संवेशने तन्वादारुरेधि प्रियो देवानां परमे सधस्ते ॐ उत्तिष्ठा प्रेहि प्रद्रौकः कृणुष्व सलिले सधस्ते तत्र त्वं पितृभिः संविधानः संसोमेन मदस्व संस्वधाभिः ॐ प्रच्यवस्व तन्वं संभरस्व माते गात्रा विहायिमो शरीरं मनोनिविष्टा मनुसंविशस्व यत्र भूमे जुषसे तत्र गच्छ ॐ वक्षसा मां पितरः सोम्यासो अञ्जन्तु देवा मधुना घृतेन चक्षुषे मा प्रतरं तारयन्तो जरसे मा जरदष्टिं वर्धन्तु ॐ
वरुणामापा पवनैः पुनन्तु ॐ मित्रा वरुणा परिमामधातामादित्या मा स्वरवो वर्धयन्तु वर्चो महीन्द्रो जनक्तु हस्तयो जनदष्टिं मा सविता कृणोतु ॐ यो ममार प्रथमो मत्यानां व्याप्रेयाय प्रथमो लोकमेतं वैवस्वतं संगमनं जनानां यमं राजानं हविषा सपर्यत ॐ परायात पितराजयातायं वो यज्ञो मधुना समक्तः दत्तो अस्मभ्यं द्रविणेह भद्रं रयीन्द्रनः सर्ववीरं दधाता ॐ कर्णाकर्षीवान् गुरुमीढो अगस्त्यः शावाश्वः सोमर्यच्चनानाः विश्वामित्रोऽयं जमदग्निरवन्तु नः कश्यपो वामदेवः ॐ विश्वामित्रजमदग्ने वसिष्ठ भरद्वाज गौतम वामदेव शर्धिर्नो अत्रिरग्रभिर्नमोभिः सुशंसासः पितरो मृणतानः ॐ कस्ये मृजानाति यन्तिरिप्रमायुर्दधानाः प्रतरं नवीयः आप्यायमानाः प्रजया धनेनाधस्यामा सुरभयो गृहेषु ॐ मञ्जते व्यञ्जते समञ्जते क्रतुं विहन्ति मधुनाभ्यञ्जते सिन्धोरुच्छ्वासे पतयन्तमुक्षणं हिरण्यपावाः पशुमास गृह्णते ॐ यद्वो मुद्रं पितरा सौम्यं च तेनो सचध्वं स्वायशसो हि भूता ते अर्वाणा कवय आशृणोता सुविदत्रा विदधे हूयमानाः ॐ ये अत्रयो अङ्गिरसो नवग्वायुष्टावन्तो रातिशाचो दधानाः दक्षिणावन्तः सुकृतो यभूस्था सत्यास्मिन् बर्हिषिमादयध्वो ॐ अधाय धाना पितरः परासः प्रत्नासो अग्नारुतमाशशानाः शुचीदयं दीध्यता मुक्थशासः क्षामाभिन्दन्तो अरुणीरपव्रन् ॐ सुकर्माणः सुरुचो देवयन्तो अयो न देवा जनिमाधमन्तः शुचन्तो अग्निं वावृधन्त इन्द्रभुर्वीं गव्या परिषदं नो अक्र ॐ आयुधे वक्षुमती पश्वो अख्यद्देवानां जनिमान्त्युग्रः मत्तासश्चिदुर्वशीरकृप्रन्वृधे चिविदर्याधुपरस्यायोः ॐ अकर्मते स्वपसो भूमारुतमवा स्रन्नुषसो विभातीः विश्वं तद्भद्रं यदवन्ति देवा बृहद्वदेम विदधे सुवीराः ॐ इन्द्रो वामरुत्वा प्राच्यादिजा पातु बाहुच्युता पृथिवीर्यामिवोपरि लोककृतावधिकृतो यजामहे ये देवानां हुतभागा इहस्था ॐ धाता मा निवृत्या दक्षिणाया दिशा पातु बाहुच्युता पृथिवीर्यामिवोपरि लोककृतावधिकृतो यजामहे ये देवानां हुतभागा इहस्था ॐ अदितिर्मादित्यैः प्रतीच्या दिशा पातु बाहुच्युता पृथिवीर्यामिवोपरि लोककृतावधिकृतो यजामहे ये देवानां हुतभागा इहस्था ॐ सोमो मा विश्वै देवैरुदीच्या दिशा पातु बाहुच्युता पृथिवीर्यामिवोपरि लोककृतावधिकृतो यजामहे ये देवानां हुतभागा इहस्था ॐ धर्ता हत्वा धरुणो धारयाता
सविताजामिवोपरि लोककृतावधिकृतो यजामहे ये देवानां हुतभागाय हस्तः ॐ प्राच्याङ्गादिशि पुरा संवृतः स्वधयामानधामि बाहुच्युता पृथिवीद्यामिवोपरि लोककृतावधिकृतो यजामहे ये देवानां हुतभागाय हस्तः ॐ दक्षिणाया द्वादशी पुरा संवृतः स्वधायामानधामि बाहुच्युता पृथिवीद्यामिवोपरि लोककृतावधिकृतो यजामहे ये देवानां हुतभागाय हस्तः ॐ प्रतीच्यां द्वादशी पुरा संवृतः सधयामानधामि बाहुच्युता पृथिवीद्यामिवोपरि लोककृतः वधिकृतो यजामहे ये देवानां हुतभागाय हस्तः ॐ बुधीच्यां द्वादशी पुरा संवृतः सधायामानधामि बाहुच्युता पृथिवीद्यामिवोपरि लोककृतः वधिकृतो यजामहे ये देवानां हुतभागाय हस्तः ॐ ध्रुवायां द्वादशी पुरा संवृतः सधायामानधामि बाहुच्युता पृथिवीद्यामिवोपरि लोककृतः वधिकृतो यजामहे ये देवानां हुतभागाय हस्तः ॐ ऊर्ध्वायां द्वादशी पुरा संवृतः सधायामानधामि बाहुच्युता पृथिवीद्यामिवोपरि लोककृतः वधिकृतो यजामहे ये देवानां हुतभागाय हस्तः ॐ धत्तासि धरुणोऽसि मंसकोऽसि ॐ मुदपूरसि मधुपूरसि वातपूरसि ॐ इतश्च मामुतश्चावतां यमे युगायतमाने यदैतं प्रवाभरन् मानुषा देवयन्तो आसीदतां स्वमुलोकं विदाने ॐ स्वातस्थे भवतामिन्दवेनो यो देवां ब्रह्मपूर्यो नमोभिः विश्लोकयेति पथ्ये वसूरिः शृण्वन्तु विश्वे अमृतासयेत ॐ त्रीणि पदानि रूपो अन्वरोहश्चतुष्पदीमन्वैतद्व्रतेन अक्षरेण प्रतिमिमीते अर्कमृतस्य नाभावभिसम्पुनाति ॐ देवेभ्यः तमवृणीत मृत्युं प्रजायै किममृतं नावृणीत बृहस्पतिर्यज्ञमतनुता ऋषिप्रियां यमस्तन्वमारिरे च ॐ त्वमग्नायीडितो जातवेदो वाढव्यानि सुरभीनि कृत्वा राधाः पितृभ्यः स्वधया ते अक्षन्नद्धित्वं देव प्रयताः वींषे ॐ आसीनासो आरुणीनामुपस्थे रयिं दत्तदाशुषे मत्याय पुत्रेभ्यः पितरस्तस्य वस्वः प्रयच्छताता इहोजं दधात ॐ अग्निश्वाताः पितरयेह गच्छता सदा सदा सतत सुप्रणीतयः अत्तो हविंषि प्रयतानि बर्हिषि रयिं च नः सर्ववीरं दधात ॐ उपभूतानः पितरा सोम्यासो बर्हिष्येषु निधिषु प्रियेषु तागमन्तो दायः श्रुवन्त्वधिब्रुवन्तु देवन्त्वस्मान् ॐ येनः पितरो ये पितामहानुजहिरे सोमपीठं वसिष्ठाः तेभिर्यमा सम्रराणो हविषु शन्नुषद्भिः प्रतिकाममत्तो ॐ ये तातृशुद्धेत्रा देहमाना होत्रा विदा सोमतष्टासो अर्कैः अग्नेय
याहि सहस्रं देववन्दैः सत्यैः कविभिः ऋषिभिर्घर्मसद्भिः ॐ ये सत्यासो हविरदो हविश्वा इन्द्रेण देवैः सरथं तुरेण आग्नेयाहि सुविधत्रेभिरर्वां परेः पूर्वैर्ऋषिभिर्घर्मसद्भिः ॐ उपसर्पमातरं भूमिमेतामुरुव्यचसं पृथिवीं सुषेवां पूर्णम्रदाः पृथिवी दक्षिणावता येषा त्वा पातु प्रपथे पुरस्तात् ॐ उच्छ्वन्स्व पृथिवीमानिवाधता सूपायनास्मै भव सूपसर्पणा माता पुत्रं यधासि चास्ध्येनं भूमौ ऊर्णुहि ॐ उच्चञ्चमाना पृथिवी सुतिष्ठतु सहस्रं मितौ बहिश्रयन्तां ते गृहासो घृतश्च्युतास्यो न विश्वाहास्मै शरणाः सन्त्वत्र ॐ उत्ते स्नभ्रामि पृथिवीं त्वत्परिमं लोकं नितधन्वो अहं दिशम् एतां सूणां पितरो धारयन्ति ते तत्र यमः साधना ते कृणोतु ॐ स्तुता मया वरदा वेदमाता प्रचोदयन्तां भावमानी द्विजानाम् आयुभ्राणं प्रजां पशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा व्रजत ब्रह्मलोकौ स्वाहा इदं गायत्र्यै तन्नमः ॐ त्र्यम्बकं यजामहे